ममोपात्त समस्त दुरितक्षयद्वारा श्री परमेश्वर प्रीत्यर्थं शुभे शोभने मुहूर्ते अद्य ब्रह्मण द्वितीयपरार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरो दक्षिणे पार्श्वे सहाब्दे अस्मिन् वर्धमाने व्यवहारिके प्रभवादि षष्टिसंवत्सराणां मध्ये पिङ्गलनाम संवत्सरे उत्तरायणे ग्रीष्मऋतौ ज्येष्ठमासे कृष्णपक्षे दशमी तिथौ शनिवासरयुक्तायाम् उत्तरभाद्रपदनक्षत्रयुक्तायाम् आयुष्मानयोगे वृश्चिकरणे विशेषेण वशिष्ठायां विशेषेण विशिष्टायाम् अस्यां शुभतिथौ श्रीनारायणप्रीत्यर्थम् अस्माकं सककुटुम्बानां क्षेम धैर्य वीर्य विजय आयुरारोग्य अष्ट ऐश्वर्य अभिवृद्ध्यर्थं समस्तमङ्गलावाप्यर्थं समस्तदुरितोपशान्त्यर्थं धर्मार्थकाममोक्षचतुर्विध पुरुषार्थसिद्ध्यर्थं यावच्छक्तिध्यान आवाहनादि पूजां करिष्ये।